शुक्रवार विशेष मध्ये श्रवणकरत दुर्गा स्तोत्र नमस्ते सिद्धसेनानी आर्यमन्दरवासिनी कुमारिकालिकापाली कपिले कृष्णपिमिङ्गले भद्रकाली नमस्तुभ्यं महाकाली नमस्तुते ते चण्डीचण्डे नमस्तुभ्यं तारिणी वरवर्णिनी। कात्यायनी महाभागे कराली विजये जये शिखिपिच्छध्वजधरे नानाभरणभूषिते अटशूलप्रहरणे खड्गखेटधारिणी गोपीन्द्रस्य अनुजे ज्येष्ठे नन्दगोपकुलोद्भवे महिषास्वप्रिये नित्यं कौशिकी पीतवासिनी अट्टहासे कोकमुखे नमस्ते स्तूरणप्रिये उमेशा शाकम्भरी श्वेते कृष्णे कैटवनाशिरी हिरण्याक्षी विरूपाक्षी सुधुम्राक्षी नमोऽस्तु ते वेदश्रुतिमहापुण्ये ब्रह्मण्ये जातवेदसी जम्बुकटकचैतेषु नित्यं सन्निहितालये त्वं ब्रह्मविद्यविद्यानं महानिद्रा च देहिनाम् स्कन्दमातर्भगवती दुर्गे कान्तारवासिनी स्वाहाकार स्वधा चैव कलाकाष्ठा सरस्वती सावित्री वेदमाता च तथा वेदान्त उच्यते